नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। अमेरिकाराष्ट्रे सियाटिल् नगरे 23-द्विसहस्रतमे वर्षे अमितवेगेन आगतेन रक्षिपुरुषवाहनघट्टनेन हतायाः जाह्नवी कुण्डली इति भारतीयविद्यार्थिन्याः परिवारेभ्यः 65-200 कोटितुल्यभारतरूप्यकाणि नष्टपरिहाररूपेण प्रदातुं नगरसभा अङ्गीकारं कृता। सियाट् नगरे रथ्या अनुप्रस्थ अवसरे एव केविन् डेड् इति रक्षिपुरुषेण चालितं वाहनं जाह्नवीकुण्डलं घट्टयति स्म। प्रतिहोरं 40 परिधि वेगरथ्यायां सः 19% किलोमीटर् वेगेन आगत्य एव तां प्रहारयति स्म। नॉर्थ ईस्टर्न सर्वकलाशालायां सूचना प्रौद्योगिकी संबंधी विषये बिरुदानंतर विद्यार्थी जाह्नवी कुण्डला झटित्येव मृदा च। जाह्नव्याः मरणम् अतीव दौर्भाग्यकरम्। एतत् नष्टपरिहारधनं परिवारेभ्यः आश्वासकरं भविष्यतीति च सियाटिल् नगरवलीगः एरिका इवान्ट् प्रास्थौत् च। बंग्लादेश राष्ट्रे समापन्ने निर्वाचने 60-वयस्कः तारिक् रहमान महोदयः राष्ट्रस्य नेतृपदम् आगतः अस्ति। 17 वर्षाणां लण्डन् नगर प्रवासजीवनात् परमेव अस्य प्रत्यागमनम् इति श्रद्धेयं भवति च। बंग्लादेश राष्ट्रस्य भूतपूर्व राष्ट्रपतिना स्वपित्रा च स्थापितः बंग्लादेश नेशनलिस्ट पार्टी अथवा BNP दलं 20 वर्षात् परम् एव पुनः प्रशासनचक्रे आयाति। BNP दलस्य कार्यकर्तृ अध्यक्षस्थाने अवरोधितं तारिक् रहमान महोदयमेव प्रधानमन्त्रिपदे दलं परिगणयति। BNP दलस्य आहत्य 97-200 मण्डलेषु 9-200 मण्डलेषु विजयित्वा प्रगल्भविजयम् अवाप। पाकिस्तान राष्ट्रेण साकम् आभिमुख्यं कृतस्य दक्षिणपक्षदल जमाअते इस्लामी संघः 68 स्थानानि सम्पादयत्। शेख् हसीना महोदयायाः अवामी लीग् दलं मत्सररङ्गात् निरुद्धमासीत्। 24-द्विसहस्रतमे वर्षे सञ्जातात् विद्यार्थी प्रक्षोभादेव तस्याः प्रक्षोभात् एव सा निष्कासिता अभवत्। निर्णायकं जयं लब्धं तारिक् रहमान महोदयं प्रति भारत प्रधानमन्त्री श्री नरेन्द्र मोदी महोदयः अभ्यनन्दयत् च। धन्यवादः।